रुशिरुवाच ये वंशता आसुराय दिव्य कुसुमाय नंदनोद भवाइ ही अर्चिता जगतांधात्री तथा गंधानुले भक्त्या ही भक्तिया समस्ता स्त्रीदशाय दिव्य प्राह प्रसाद दश मुखी समस्तान प्रानतान सुरान व्रियतान्त्रिदशास् सर्वे यदस्मत्तोऽभिवाञ्छितं ददाम्यहमतिप्रीत्यास्तवैर्येभिः सुपूजिता देवावूचुः भगवत्या कृतं सर्वं किञ्चिदवशिष्यते यद महिषासुरः यदि चापि व रोदे महेश्वरि संस्मृता संस्मृता त्वन्नो हिंसेत्थः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वित्तर्धि विभवै वृद्धये स्मत् प्रसन्ना भवत्थ सर्वदाबिके